अथ 27 सर्गः। खरन्तु रामाभिमुखम् प्रयान्तम् वाहिनीपतिः राक्षसस्त्रिशिरा नाम सन्निपत्येदमब्रवीत्। माम् नियोजय विक्रान्तम् त्वन्निवर्तस्व साहसात्। पश्य रामम् महाबाहुम् संयुगे विनिपातितम्। प्रतिजानामि ते सत्यमायुधम् चाहमालभे। यथा रामम् वधिष्यामि वधार्हम् सर्वरक्षसाम्। अहम् वास्यरणे मृत्युरेष वा समरे मम। विनिवर्त्य रणोत्साहम् मुहूर्तम् प्राश्निको भव। प्रहृष्टो वाहते रामे जनस्थानम् प्रयास्यसि। मयि वा निहते रामम् संयुगाय प्रयास्यसि। खरस्त्रिशिरसा तेन मृत्युलोभात् प्रसादितः। गच्छ युध्येत्यनुज्ञातो राघवाभिमुखो ययौ। त्रिशिरास्तु रथेनैव वाजियुक्तेन भास्वता। अभ्यद्रवद्रणे रामम् त्रिशृङ्ग इव पर्वतः। शरधारा समूहान् स महामेघ इवोत्सृजन्। यथृजत्सदृशम् नादम् जलार्द्रस्येव दुन्दुभेः। आगच्छन्तम् त्रिशिरसम् राक्षसम् प्रेक्ष्य राघवः। धनुषा प्रतिजग्राह विधन्वन् सायकाञ्छितान्। ससम्प्रहारस्तु मुलो राम त्रिशिरसोस्तदा। सम्बभूवाति बलिनो सिंहकुञ्जरयोरिव। ततस्त्रिशिरसा बाणैर्ललाटे ताडितस्त्रिभिः। अमर्षि कुपितो रामः संरब्ध इदमब्रवीत्। अहो विक्रमशूरस्य राक्षसस्येदृशम् बलम्। पुष्पैरिव शरैर्योऽहम् ललाटेऽस्मि परीक्षतः। ममापि प्रतिगृह्णीष्व शरांश्चापगुणाच्युतान्। एवमुक्त्वा सुसंरब्धः शराणाशीविशोपमान्। त्रिशिरो वक्षसि क्रुद्धो निजघान 14। चतुर्भ्यस्तुरगानस्य शरैः सन्नतपर्वभिः। न्यपातयत तेजस्वी चतुरस्तस्य वाजिनः। अष्टभिः सायकैः सूतम् रथोपस्थेऽन्यपातयत्। रामश्चिच्छेदबाणेन ध्वजम् चास्य समुच्छ्रितम्। ततो हतरथात् तस्मादुत्पतन्तम् निशाचरम्। चिच्छेद रामस्तम् बाणैर्हृदये सोऽभवज्जडः। सायकैश्चाप्रमेयात्मा सामर्षस्तस्य रक्षसः। शिरांस्यपातयत्रीणि वेगवद्भिस्त्रिभिः शरैः। सधूमशोणितोद्गारी रामबाणाभिपीडितः। न्यपतत्पतितैः पूर्वम् समरस्थो निशाचरः। हतशेषास्ततो भग्ना राक्षसाः खरसंश्रयाः। द्रवन्ति स्म न तिष्ठन्ति व्याघ्रत्रस्ता मृगा इव। तान् खरोद्रवतो दृष्ट्वा निवर्त्य ऋषितस्त्वरन्। राममेवाभिदुद्राव राहुश्चन्द्रमसं यथा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 27 सर्गः।